इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य अहमदाबाद मेट्रो रेल परियोजनायाः द्वितीय चरणस्य अपि च सूरत मेट्रो रेल परियोजनायाः दृश्य श्रव्य प्रणाल्या आधारशिलां संस्थापितवान्। कोरोना महामार्याः स्वस्थता प्रतिशतता प्रवर्ध्य 95.96% संवृत्ता। द्विलक्षतोधिका जनाः गतदिवसयोः कोविड 19 सूच्यौषधलाभं प्राप्तवन्तः। ब्रिटेनदेशेन प्रधानमन्त्री नरेन्द्र मोदी G7 सम्मेलने सहभागितायै समाहूतः। अपि च क्रीडा वार्तासु। वर्षाबाधिते चतुर्थ दिवसे अद्य भारतेन लक्ष्यम् अनुक्रीडता चत्वारो धावनांकाः अर्जिताः। श्वः स्पर्धायाः अन्तिमो दिवसः। कोरोना महामार्याः विरुद्धं देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अहमदाबाद मेट्रो रेल परियोजनायाः तथा च सूरत मेट्रो रेल परियोजनायाः दृश्य श्रव्य संवाद प्रणाल्या भूमिपूजनं विहितवान्। एताभ्यां मेट्रो परियोजनाभ्याम् एतेषु नगरेषु पर्यावरण अनुकूलां तीव्रा गतिः जनपरिवहन प्रणाली च उपलब्धा भविष्यति। अहमदाबाद मेट्रो रेल परियोजनायाः द्वितीय चरणं 25.28 किलोमीटरमितं भविष्यति। अस्याः परियोजनायाः कृते अनुमानित व्ययः 84.35 लाख कोटि रूप्यकाणि भविष्यति। अस्मिन् अवसरे प्रधानमन्त्री प्रावोचत् यत् एताभ्यां परियोजनाभ्यां देशस्य प्रमुख केन्द्राभ्यां अहमदाबाद सूरताभ्यां महान् उपहारः प्राप्तः। प्रधानमन्त्री अवादीत् यत् बस मेट्रो रेल प्रणालीनां परस्परं योजनेन अत्याधुनिक परिवहन व्यवस्थायाः निर्माणं क्रियते। अधुना इमाः सर्वाः प्रणाल्यः सामूहिक प्रणालीरूपेण कार्यं करिष्यति। अधुना देशे कोविड महामार्या स्वस्थता प्रतिशतता प्रवर्ध्य 96.59% अंकिता। अद्यावधि 11,000+ द्विलक्षोत्तरैककोटिजनाः स्वस्थीभूताः। विगते अहोरात्रे 88.77 लाख रोगिणः प्रकाशे आयान्ति। सहैव भूयोऽपि 15,000 रोगिणः अस्मात् संक्रमणात् स्वस्थीभूय प्रत्यागताः। एवञ्च अनेन संक्रमणेन 45.1% रोगिणः कालकवलिता अभवन्। साम्प्रतं स्वस्थीभूतानां जनानां संख्या संक्रमितानां अपेक्षया सबला वर्तते। स्वास्थ्यमन्त्रालयेन प्रोक्तं यत् विश्वस्य बृहत्तमस्य सूच्यौषधाभियानस्य द्वितीय दिवसे राज्येषु 53.5 लाख शिविराणि आयोजितानि, यस्मिन् 270.7 लाख लाभार्थिनः लाभान्विताः। अपर स्वास्थ्य सचिवेन डॉ मनोहर अगनानी वर्येण देहल्यां वार्ताहरान् सम्बोधयता निगदितं यत् द्वयोः दिवसयोः अद्यावधि 1,30,000+ लाभार्थिनः सूच्यौषधिं प्राप्तवन्तः। तेन इदमपि प्रतिपादितं यत् सूच्यौषधाभियानस्य समीक्षायै कार्याणां योजनां योजयितुं राज्यैः केन्द्रशासित प्रदेशैः च सार्धं ह्यः उपवेशनमेकम् आयोजितम् आसीत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च newsonair चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी मासस्यास्य 31 दिनांके मन की बात इति कार्यक्रमे देशीयैः वैदेशिकैश्च जनैश्च साकं स्वीय विचारान् प्रकटयिष्यति।
प्रधानमन्त्रिणो मासिक कार्यक्रमस्य इदं त्रिसप्ततितमं संस्करणं भविष्यति। जनाः नमो एप इति चरिष्णुतन्त्र माध्यमेन उत वा माई गवर्नमेंट मुक्त तन्त्रांशे स्वविचारान् प्रेषयितुं शक्नुवन्ति। सहैव तैः 1800117800 इति निःशुल्कं चलदूरभाषे अपि विचारान् स्वसन्देशान् हिन्दीभाषायाम् अथवा आंग्लभाषायां श्रोतुं शक्यते इति। ब्रिटेनदेशेन G7 इत्यस्मिन् उपवेशने अतिथिरूपेण प्रधानमन्त्री नरेन्द्रमोदी आमन्त्रितः। उपवेशनमिदं अस्य वर्षस्य जूनमासे भविता। ब्रिटेन सम्बद्ध उच्चायोगेन निगदितं यत् उपवेशनात् प्राक् ब्रिटेनदेशस्य प्रधानमन्त्री बोरिस जॉनसनवर्यः अपि भारतं प्रति यात्रां विधास्यति इति। अवधेयास्पदं वर्तते यत् कोरोना महामार्याः कारणेन जॉनसनवर्यस्य यात्रा स्थगिता आसीत्। अवधेयास्पदं वर्तते यत् G7 इत्यस्मिन् उपवेशने ब्रिटेन, कनाडा, फ्रांस, जर्मनी, इटली, जापान, अमेरिका प्रभृतयः यूरोपीय संघ देशाः सम्मिलिताः विद्यन्ते। सहैव उपवेशने अस्मिन् विश्वस्य सर्वाधिकाः विकसिताः महत्वपूर्णाश्च देशाः वर्तन्ते। एवञ्च उपवेशने विभिन्नेषु विषयेषु गाम्भीर्या चर्चापि समनुष्ठास्यति। ब्रिटेनदेशेन भारतं प्रति विश्वस्य औषधालयः इत्युक्ता सूच्यौषध उत्पादनक्षेत्रे अस्य प्रशंसा विहिता। स्वास्थ्यमन्त्री डॉ हर्षवर्धनः अद्य अखिल भारतीय आयुर्विज्ञान संस्थाने नवनिर्मितस्य दग्ध प्लास्टिक विधि चिकित्सा खण्डस्य उद्घाटनं विहितम्। श्री हर्षवर्धनः प्रावोचत् यत् अयं खण्डः 15,000 सद्योदग्धानां चिकित्सायै साधन सम्पन्नो अस्ति। स्वास्थ्यमन्त्री सविश्वासं प्रत्यपादयत् यत् अनेन विदग्धानां मृत्युमितौ अपचितिः अवश्यं भविष्यति। केन्द्रीय मार्ग परिवहन एवं राजमार्ग मन्त्रिणा नितिन गडकरी वर्येण भणितं यत् अस्य वर्षस्य मार्च मासस्य अन्ते प्रतिदिनं 40 किलोमीटरात्मकं मार्गस्य लक्ष्यं प्राप्यते। तेनोक्तं यत् सर्वकारः प्रतिदिनं 30 किलोमीटरात्मकं मार्गनिर्माणस्य लक्ष्यं प्राप्तवान्। सः नवदेहल्यां राष्ट्रिय मार्ग सुरक्षा मासस्य उद्बोधनानन्तरं वार्ताहरान् समबोधयत् यत् देशे मार्ग दुर्घटनासु प्रतिदिनं 15,400 जनाः दिवंगताः भवन्ति। सर्वकारः दुर्घटना इमाः कटिबद्धो वर्तते इति। अवसरेऽस्मिन् रक्षामन्त्रिणा राजनाथसिंहेन प्रोदितं यत् मार्गनिर्माणं अर्थव्यवस्था विकासाय अनिवार्या जीवनरेखा विद्यते। सहैव देशस्य विकासाय मार्गाणां योगदानं अभूतपूर्वम्। कार्यक्रमेऽस्मिन् नीति आयोगस्य मुख्य कार्यकारी अधिकारिणी अमिताभ कान्तेन उक्तं यत् सर्वकारेण मार्ग सुरक्षायै विभिन्नानि कार्याणि कृतानि। अद्य भारतेन जापानदेशेन च सहयोगपत्रं हस्ताक्षरितम्। अस्मिन् सहयोगपत्रे कौशलसम्पन्नानां क्रमिकाणां कृते सम्यक् व्यवस्थां प्रदातुं सहयोग सहभागिता विवरणितास्ति। सहयोगपत्रे भारतस्य पक्षतः विदेशसचिवः हर्षवर्धन श्रृंगला तथा च जापानपक्षतः राजदूतः सुजुकी संतोषी हस्ताक्षराणि विहितवन्तौ। सहयोगपत्रद्वारा कौशलसम्पन्नजनान् भारतात् जापानं प्रति सम्प्रेषणे साहाय्यं मेलिष्यति। पत्रस्यास्य अन्तर्गतं 14 कौशलानि आगच्छन्ति, यानि कर्मिषु अवश्यं भवेयुः। अपि क्रीडावार्तासु। ब्रिस्बेन क्रीडांगणे अनुवर्तमानायां क्रिकेट निकषस्पर्धायां चतुर्थे दिवसे क्रीडा समाप्तौ भारतेन 0 हानिपुरस्सरं 4 धावनांकाः समर्जिताः सन्ति। ऑस्ट्रेलिया दलेन भारताय 28+300 धावनांकानां लक्ष्यं स्थापितम् अस्ति। इति वार्ताः।